सदा सर्वत्र गोविन्दा गो गोविन्द गोविन्द जीवनस्मरणम् गोविन्द गोविन्द क्रमेण सर्गे परिवर्धमाने कदापि दिव्यासनकादयस्ते भवद्विलोकाय विकुण्ठलोकम् प्रपेदिरे मारुतमन्दिरे च मनोज्ञनैः श्रेयसकाननाद्यैर् अनेकवापी मणिमन्दिरैश्च अनूपमन्तं भवतो निकेतं मुनीश्वराः भवद्दिदृक्षोन् भवनं विवेक्षोन् द्वास्थौ जयस्तान् विजयोऽप्यरुन्धाम् ते तेषाञ्च चित्ते पदमापकोपः सर्वं भव प्रेरणयैव भूमन् वैकुण्ठलोकानुचित प्रचेष्टौ कष्टौ युवाम् दैत्यगतिम् भजेतम् इति प्रशप्तौ भवदाश्रितौ तौ हरिस्मृतिर्नोऽस्विति नेमतुस्तान् तदेतदाज्ञाय भवानवाप्तः सहैव लक्ष्म्या बहिरम्बुजाक्ष स्थानभिराममूर्त्या प्रसाद्य गीर्भिस्तुवतो मुनीन्द्रान् अनन्यनाथावथ पार्शदौतौ संरम्भयोगेन भवैस्त्रिभिर्मामुपेतमित्यात्तकृपम् न्यगादिः त्वदीयभृत्यावथ काश्यपातौ द्वौ सन्ध्यासमुत्पादनकष्टचेष्टौ यमौ च लोकस्य यमाविवान्यौ हिरण्यपूर्वः कशिपुः किलैकः परो हिरण्याक्ष इति प्रतीतः उभौ भवन्नाथमशेषलोकम् निजवासनान्धौ तयोर्हिरण्याक्षमहासुरेन्द्रो क्षमः सुरेन्द्रो रणाय धावन्ननवाप्तवैरी भवत्प्रियाक्ष्माम् सलिले निमज्ज चचार गर्वाद्विनदन् गदावान् ततो निशम्य स्वाम् भक्तैकदृश्यस्य कृपानिधे त्वम् निरुन्धिरोगान् मरुदालयेश नारायण